वीरान्मानो रुद्रभामिथो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते कोऽघ्नउत पूरुषघ्ने जयद्वीराय सुम्नमस्मेते अस्तु। रक्षा च नो अभिषदेव ब्रूह्यदा च न शर्म यच्छति वर्गाः। स्तुहि श्रुतं दत्तसदं युवानं मृगं न भीममुपहन्तु मुद्रम्। मृडाचरित्रे रुद्रस्थवानो अन्यन्ते अस्मिन्नवपन्तु सेनाः। परिणो रुद्रस्य हेतुर्नक्तो परिद्वेषस्य दुर्मतिरघायोः। विकिरितविलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रगुं हेतयोन्यमस्वन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुनो तन्मसि अस्मिन् ॐ कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्रमन्त्र औषधास्त्र शस्त्राणि संहर संहर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय शत्रूनाशय नाशय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभनकराय हुं फट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ ॐ कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्रमन्त्र औषधास्त्र शस्त्राणि संहर संहर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय शत्रूनाशय नाशय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभनकराय हुं फट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ ॐ कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्रमन्त्र औषधास्त्र शस्त्राणि संहर संहर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय शत्रूनाशय नाशय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभनकराय हुं फट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ ॐ कृष्णाय गोविन्दाय।